पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्।